శివభుజంగ ప్రయాత స్తోత్రం తల్లి దహన సంస్కారాల అగ్ని కోసం ఆది శంకరాచార్యుల వారు శివుణ్ణి స్తుతించిన స్తోత్రం శివభుజంగ ప్రయాత స్తోత్రం కృపా సాగరాయ సుకావ్యప్రదాయ ప్రణం రాఖిలాభీష్ట సంయకాయ यतीन्द्रैरूपास्याङ्घ्रिपाथोरुहाय प्रबोधप्रदात्रे नमः शङ्कराय चिदानन्दरूपाय चिन्मुद्रिकोद्यत्कराय सपर्यायरूपाय तुभ्यं मुदा गीयमानाय वेदोत्तमाङ्गैः श्रितानन्ददात्रे नमः शङ्कराय जटाजूटमध्ये पुरा या सुराणां रूपस्य शम्भो गले मल्लिका मालिका व्याजतस्ते विभातीति मन्ये गुरो किं तथैव न केन्दुप्रभाधूत नम्रालिहाथान्धकार व्रजायाब्जमन्दस्मिताय महामोहपाथो निधिर्भाडबाय प्रशान्ताय कुर्मो नमः शङ्कराय प्रणम्रान्तरङ्गाब्जबोधप्रदात्रे दिवारात्रमव्याहतोस्त्राय कामं क्षपेसाय चित्राय लक्ष्मक्षयाभ्यां विहीनाय कुर्मो नमः प्रणम्रास्य पाथोजमोदप्रदात्रे सदां तस्तमस्तोम संहारकर्त्रे रजन्यामपीदप्रकाशाय कुर्मो ह्यपूर्वाय पूष्णे नमः शङ्कराय नतानां हृदब्जानि फुल्लानि शीघ्रं करोम्यासुयोगप्रदानेन नूनं प्रबोधाय चेत्थं सरोजानि तस्य प्रफुल्लानि किं भो गुरो ब्रूहि मह्यम् प्रभादूतचन्द्रायुतायाखिलेष्टप्रदायानतानां समूहाय शीघ्रं प्रतिपायनं नम्रौघदुःखाघपङ्क्तेर्मुदा सर्वदा स्यान् शङ्कराय विनिष्कासितानि स तत्त्वावबोधान्नतानां मनोभ्यो ह्यनन्याश्रयाणि रजांसि प्रपन्नानि पादाम्बुजातं गुरो मतेर्वेदशीर्षाध्वसंप्रापकाय नतानां जनानां कृपार्थै कटाक्षै तथेः पापबृन्दस्य शीघ्रं निहन्त्रे स्मितास्याय कुर्मो नमः शङ्कराय सुपर्वोक्तिगन्धेन हीनाय तूर्णम् पुरा तोटकायाखिलज्ञानदात्रे प्रवालीयगर्वापहारस्य कर्त्रे पदाब्जम्रदिम्ना नमः शङ्कराय भवां भोधिमग्नाञ्जनां दुःखयुक्तान् जवादुद्धिधीर्षुर्भवानि ोमम् विदित्वा हि ते कीर्तिमन्यादृशाम्भो सुखं निर्विशङ्कः स्वपिं यस्तयत्नतः इति श्रीशङ्कराचार्यभुजङ्गप्रयातस्तोत्रम्